Hare Krishna, everyone. We have learned Mukundamala Stotram. We are recording Mukundamala in batches of 10 shlokas each. And today I will be reciting shloka numbers 11 to 20 for recording purposes. Mukundamala Stotram by Kulasekara Alva. So I commence with Sutra number 11. भवजलधिगतानां द्वन्द्ववाताहतानां सुतदुहितृकलत्रत्राणभारार्दितानां विषमविषयतो ये मज्जताम् आप्लवानां भवति शरणं एको विष्णुपोतो नराणाम्. सूत्र नंबर 12. भवजलधिमगाधं दुस्तरं निस्तरेयम् कथम् अहम् इति चेतो मास्मगाकातरत्वम् सरसिजदृशि देवे तारकी भक्तिरेका नरकभिधि निषन्ना तारयिष्यत्यवश्यम्. Verse number 13. तृष्णातो ये मदन पवनोद्धूत मोहोर्मिमाले दारावर्ते तनय सहज ग्राह संघाकुले च संसाराख्ये महति जलधौ मज्जतां नस्त्रिधामन् पादाम्भोजे वरद भवतो भक्तिनावं प्रयच्छ. Verse number 14. पृथ्वी रेणुरणुपयांसि कणिका फल्गुस्फुलिङ्गो लघुः तेजो निःश्वसनं मरुत्तनुतरं रन्ध्रं सूक्ष्मं नभः क्षुद्रा रुद्रपितामह प्रभृतय कीटा समस्तासुराः दृष्टे यत्र स तारको विजयते श्रीपादधूलिकणाः. Verse number 50. हे लोकाश्रेणुत प्रसूति मरण व्याधेश्चिकित्साम् इमाम् योगज्ञा समुदाहरन्ति मुनयो यां याज्ञवल्क्यादयः अन्तर्ज्योतिरमेयम् एकम् अमृतं कृष्णाख्यम् आपीयताम् तत्पीतं परम औषधं वितनुते निर्वाणम् आत्यन्तिकम्. Verse number 16. हे मर्त्या परमं हितं श्रेणुत वो वक्ष्यामि संक्षेपतः संसारार्णवम् आपदूर्मि बहुलं सम्यक् प्रविश्य स्थिताः नानाज्ञानम् अपास्य चेतसि नमो नारायणेत्यमुम् मंत्रं स प्रणवं प्रणाम सहितं
प्रणाम सहितं प्रावर्तयाध्वं मुहुः यद्वं मुहुः. Verse number 70. नाथेन पुरुषोत्तमे त्रिजगताम् एकाधिपे चेतसा सेव्ये स्वस्य पदस्य दातरि पदे नारायणे तिष्ठति यं केचित् पुरुषाधमं कतिपयग्रामेशम् अल्पार्थदम् सेवायै मृगयामहे नरमहो मूढावराकावयम्. Verse number 18. बद्धेनाञ्जलिना नतेन शिरसा गात्रैः स रोमोद्गमैः कण्ठेन स्वरगद्गदेन नयनेनोद्धीर्न भास्पाम्बुना नित्यं त्वच्चरणारविन्दयुगलध्यानामृतस्वादिनाम् अस्माकं सरसीरुहाक्ष सततं सम्पद्यतां जीवितम्. Verse number 19. Yat Krishna pranipata dolidabalam tadvarshma tadvaishiraha te netre tamasojjite suruchire yabhyam harir drishyate सा बुद्धिर्विमलेन्दु शङ्खधवला या माधव ध्यायिनी सा जिह्वामृतवर्षिणी प्रतिपदम् या स्तौति नारायणम्. Verse number 20. जिह्वे कीर्तय केशवं मुररिपुं चेतो भज श्रीधरम् पाणिद्वन्द्वसमर्चयाच्युत कथा श्रोत्रद्वय त्वं शृणु कृष्णं लोकय लोचनद्वय हरेर्गच्छाङ्घ्रियुग्मालयम् जिग्रघ्राण मुकुन्द पाद तुलसीम् मूर्धन्यमादोक्षजम्. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे